अथ श्री पृथ्वी गीता त्रयोदशोऽध्यायः। क्षेत्रबीज रहस्ययोगः। मानव उवाच हे पृथ्वी मातरं देवी क्षेत्रस्य रहस्ये प्रभो बीजस्य चैव महात्म्यं वक्तुमर्हस्य शेषतः। किं क्षेत्रं किं च बीजं वे किं ज्ञेयं जीवनस्य च एतन्मे संशयं देवी छेतुर्मर्हसि सुब्रते। पृथ्वी उवाच इदं शरीरं क्षेत्रं स्यात् कर्म बीजानुकम्पितम् अस्मिन् क्षेत्रे वर्धते वे जीवनस्य महद्वपुः। यथा भूमौ क्षिप्तमेकं बीजं वृक्षत्वमृच्छति तथा गर्भे स्थितं बीजं जीवदेहं प्रपद्यते। भूमिर्धात्री वनस्पतीनां गर्भो धात्री शरीरिणां धारणे पोषणे चैव उभे मात्रे स्वरूपिणी। अहमेव धरा नित्यं सर्वबीजानुधारिणी मदीयशक्तिं संयुक्ता सर्वजीवनमुत्थितम्। बीजे सूक्ष्मं भविष्यं हि वृक्षरूपेण तिष्ठति। एवं जीवस्य संभाव्यं गर्भबीजे निगोहितं नाल्पं बीजमिति ज्ञेयं तत्र विश्वस्य संभवः। सूक्ष्मे अपि परमं शक्तिरस्ति सृष्टे सनातनी। बीजं क्षेत्रं च संयोगात् जीवनं संप्रजायते। वियोगे तु पुनस्तेषां रूपभेदः प्रजायते। मृता पोषयते वृक्षं जलवाव्यग्निसंयुता माता पोषयते गर्भं प्रेम रक्तप्रवाहतः। अन्नं भूमे प्रसादो वे गर्भस्यापि विकासकृते अन्नेन धार्यते देहो जीवनस्य च कारणम्। यो बीजस्यावमानं वे करोति मोहचेतसा सजीवनस्य मूलं वे न जानाति कथंचन। वृक्षबीजं च जीवबीजं भिन्नरूपे व्यवस्थिते मूलशक्तिस्तयोरेकास्ति मातृभावप्रकाशिनी। पृथिव्यां यानि भूतानि दृश्यन्ते सचराचरं सर्वेषां बीजरूपेण एकमेव रहो स्थितम्। न कस्यते स्वयमुत्पन्नो न स्वयंभू शरीरभृते सर्वे मातृकृपायुक्ताः सर्वे बीजे समुद्भवा। गर्भोऽपि भूमिरूपो वे भूमिरपि महागर्भः उभयोर्धारणा शक्तिः मदीया एव संस्थिता। यथा गर्भे शिशुर्वृद्ध्यं शनिर्गच्छति नित्यशः तथा भूमौ स्थितं बीजं वृक्षत्वं प्रतिपद्यते। न दृश्यते विकासोऽयं प्रतिक्षणमिह क्वचित् कालस्य सहकार्येण पूर्णत्वं संप्रजायते। अतः धैर्यं समाश्रित्य कर्म कुर्वन्ति बुद्धिमान् प्रकृतेः शिक्षया नित्यं सिद्धिमाप्नुवते ध्रुवम्। यः पश्यति समं भावं बीजे गर्भे च मानवः सजीवनस्य रहस्यं वे सम्यक् जानाति तत्त्वतः। क्षेत्रज्ञः सजीवभावो यः क्षेत्रे वर्तते सदा देहं ज्ञात्वा पृथक् तस्मात् आत्मतत्त्वं प्रबुध्यते। देहो जायते वर्धते च क्षीयते नश्यति ध्रुवम्। जीवनस्य प्रवाहस्तु नित्यः कालातिगो मतः। अनेक देहधारी च जीवः शिक्षां प्रपद्यते। यत्र छात्रो गुरुगृहे पाठमेकं पुनः पुनः धर्मार्थे जन्म लभते जीवो लोकहिताय च स्वार्थमात्रे परः भूत्वा मार्गभ्रष्टो नरो भवेत्। क्षेत्रस्य रक्षणं कार्यं बीजस्यापि विशेषतः भूमेर्गर्भस्य चैवेतत् परमं धर्मलक्षणं। न हिंसादर्भमज्ञानात् न बीजं नाशयेन्नरः उभयोर्जीवनं सुप्तं भवितव्यं प्रतिष्ठितम्।
यः सर्वेषु च भूतेषु मातृभावं प्रपश्यति स बीजेषु च जीवन्तं दिव्यचैतन्यमीक्षते। अहमेव क्षेत्ररूपा च बीजपोषणकारिणीं सर्वजीवननिर्माणे नित्ययुक्तः जगद्वरा। वनस्पतीनां लोकश्च प्राणिनां लोक एव च उभौ मदीय शिक्षायाः महानो पाठशालकौ। यत्र प्रेमे तत्र वृद्धिः यत्र द्वेषस्ततो क्षयः। अयं नियमः प्रकृतिर्नित्यं सर्वत्र दृश्यते। ज्ञानेन सहितं कर्म धर्मेण सहितं मनः एते बीजाः शुभा प्रोक्ता देवत्वस्य विकासकाः। लोभो द्वेषश्च हिंसा च अज्ञानं च तमोमयम् एते दोष बीजाः प्रोक्ता दुःखवृक्षस्य कारणम्। अतः पुत्राः शुभं बीजं हृदये क्षेत्रे निवेशयेत्। सत्यं प्रेम दया शान्ति जीवने संप्ररोपयेत्। ततो भविष्यति लोके सुखवृक्षः फलप्रदः यस्य छायां समाश्रित्य मोदन्ते सर्वजन्तवः। इति ते कथितं पुत्र क्षेत्रबीजे रहस्यकम् यज्ञात्वा मानवो लोके मातृज्ञानं समश्नुते। इति श्री पृथ्वीगीतायां क्षेत्रबीजरहस्ययोगः नाम 13 अध्यायः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः।